శ్రీ గురుభ్యో నమః. ఆదిత్య హృదయం నేర్చుకుందాం. ధ్యానం. నమః సవిత్రే నమః సవిత్రే నమః సవిత్రే నమః సవిత్రే జగదేక చక్షుషే జగదేక చక్షుషే జగదేక చక్షుషే జగదేక చక్షుషే జగత్ప్రసూతి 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 స్థితినాశహేతవే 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 త్రయీమయాయ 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 త్రిగుణాత్మధారిణే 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 విరించి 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 నారాయణ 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 శంకరాత్మనే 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 నమః సవిత్రే జగదేక చక్షుషే నమః సవిత్రే జగదేక చక్షుషే జగత్ప్రసూతి స్థితినాశహేతవే జగత్ప్రసూతి స్థితినాశహేతవే త్రయీమయాయ త్రిగుణాత్మధారిణే త్రయీమయాయ త్రిగుణాత్మధారిణే విరించి నారాయణ శంకరాత్మనే విరించి నారాయణ శంకరాత్మనే. ఆదిత్య హృదయం. తతో యుద్ధ తతో యుద్ధ తతో యుద్ధ తతో యుద్ధ పరిశ్రాంతం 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 సమరే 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 చింతయా స్థితం చింతయా స్థితం చింతయా స్థితం చింతయా స్థితం తతో యుద్ధ పరిశ్రాంతం తతో యుద్ధ పరిశ్రాంతం సమరే చింతయా స్థితం సమరే చింతయా స్థితం రావణం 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 చాగ్రతో దృష్ట్వా చాగ్రతో దృష్ట్వా చాగ్రతో దృష్ట్వా చాగ్రతో దృష్ట్వా యుద్ధాయ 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 సముపస్థితం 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 రావణం చాగ్రతో దృష్ట్వా రావణం చాగ్రతో దృష్ట్వా యుద్ధాయ సముపస్థితం యుద్ధాయ సముపస్థితం తతో యుద్ధ పరిశ్రాంతం సమరే చింతయా స్థితం రావణం చాగ్రతో దృష్ట్వా యుద్ధాయ సముపస్థితం తతో యుద్ధ పరిశ్రాంతం సమరే చింతయా స్థితం రావణం చాగ్రతో దృష్ట్వా యుద్ధాయ సముపస్థితం దైవతైశ్చ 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 సమాగమ్య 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 ద్రష్టుమభ్యాగతో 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 రణం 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 దైవతైశ్చ సమాగమ్య దైవతైశ్చ సమాగమ్య ద్రష్టుమభ్యాగతో రణం ద్రష్టుమభ్యాగతో రణం ఉపాగమ్య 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 అబ్రవీత్ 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 రామం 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 రామం
अगस्त्यो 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 भगवान् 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 ऋषिः ऋषिः उपागम्याब्रवीद्रामम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः अगस्त्यो भगवान् ऋषिः दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम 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 महाबाहो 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 शृणु गुह्यम् शृणु गुह्यम् शृणु गुह्यम् शृणु गुह्यम् सनातनम् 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 राम राम महाबाहो राम राम महाबाहो शृणु गुह्यम् सनातनम् शृणु गुह्यम् सनातनम् येन सर्वा येन सर्वा येन सर्वा येन सर्वा नरीन्वत्सा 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 समरे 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 विजयिष्यसि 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 येन सर्वा नरीन्वत्स येन सर्वा नरीन्वत्स समरे विजयिष्यसि समरे विजयिष्यसि राम राम महाबाहो शृणु गुह्यम् सनातनम् येन सर्वा नरीन्वत्स समरे विजयिष्यसि राम राम महाबाहो शृणु गुह्यम् सनातनम् येन सर्वा नरीन्वत्स समरे विजयिष्यसि आदित्यहृदयम् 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 पुण्यम् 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 सर्वशत्रु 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 विनाशनम् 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 आदित्यहृदयम् पुण्यम् आदित्यहृदयम् पुण्यम् आदित्यहृदयम् पुण्यम् आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् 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 जयावहम् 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 जपेन्नित्यम् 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 अक्षय्यम् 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 परमं शिवम् परमं शिवम् परमं शिवम् परमं शिवम् जयावहम् जपेन्नित्यम् जयावहम् जपेन्नित्यम् अक्षय्यम् परमं शिवम् अक्षय्यम् परमं शिवम् आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपेन्नित्यम् अक्षय्यम् परमं शिवम्
आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गल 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 माङ्गल्यम् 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 सर्वपाप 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 प्रणाशनम् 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 सर्वमङ्गलमाङ्गल्यम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् सर्वपापप्रणाशनम् चिन्ताशोक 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 प्रशमनम् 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 आयुर्वर्धनम् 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 उत्तमम् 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 चिन्ताशोकप्रशमनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् आयुर्वर्धनमुत्तमम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तम् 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 समुद्यन्तम् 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 देवासुर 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 नमस्कृतम् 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 पूजयस्व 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 विवस्वन्तम् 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 भास्करम् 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 भुवनेश्वरम् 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 रश्मिमन्तम् समुद्यन्तम् रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् भास्करम् भुवनेश्वरम् रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवात्मको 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 ह्येष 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 तेजस्वी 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 रश्मिभावनः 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 सर्वदेवात्मको ह्येष सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः
तेजस्वी रश्मिभावनः एष एष देवासुरगणान् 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 लोकान् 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 पाति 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 गभस्तिभिः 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 एष देवासुरगणान् एष देवासुरगणान् लोकान् पाति गभस्तिभिः लोकान् पाति गभस्तिभिः सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च एष ब्रह्मा च एष ब्रह्मा च एष ब्रह्मा च विष्णुश्च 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 शिवः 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 स्कन्दः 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 प्रजापतिः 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 एष ब्रह्मा च विष्णुश्च एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः शिवः स्कन्दः प्रजापतिः महेन्द्रो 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 धनदः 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 कालो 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 यमः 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 सोमो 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 ह्यपाम्पतिः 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 महेन्द्रो धनदः कालो महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः यमः सोमो ह्यपाम्पतिः महेन्द्रो धनदः कालो महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः यमः सोमो ह्यपाम्पतिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो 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 वसवः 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 साध्या साध्या ह्यस्विनौ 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 मरुतो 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 मनुः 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 पितरो वसवः साध्या पितरो वसवः साध्या ह्यस्विनौ मरुतो मनुः ह्यस्विनौ मरुतो मनुः वायुर्वह्निः वायुर्वह्निः प्रजाप्राणः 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 ऋतुकर्ता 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 प्रभाकरः
प्रभाकरः प्रभाकरः प्रभाकरः वायुर्वह्निः प्रजाप्राणः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः ऋतुकर्ता प्रभाकरः पितरो वसवः साध्या ह्यस्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः पितरो वसवः साध्या ह्यस्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः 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 सविता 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 सूर्यः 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 खगः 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 पूषा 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 गभस्तिमान् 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 आदित्यः सविता सूर्यः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् खगः पूषा गभस्तिमान् सुवर्णसदृशो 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 भानुः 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 हिरण्यरेता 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 दिवाकरः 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 सुवर्णसदृशो भानुः सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हिरण्यरेता दिवाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिदस्व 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 सहस्रार्चिः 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 सप्तसप्तिर् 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 मरीचिमान् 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 हरिदस्व सहस्रार्चिः हरिदस्व सहस्रार्चिः सप्तसप्तिर्मरीचिमान् सप्तसप्तिर्मरीचिमान् तिमिरो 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 मदनः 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 शम्भुः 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 त्वष्टा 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 मार्ताण्ड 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 अंशुमान् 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 तिमिरोन्मथनः शम्भुः तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् त्वष्टा मार्ताण्ड अंशुमान् हरिदस्व सहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् हरिदस्व सहस्रार्चिः सप्तसप्तिर्मरीचिमान्
तिमिरोन्मथनस्यम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भ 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 शिशिर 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 तपनो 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 भास्करो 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 रविः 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 हिरण्यगर्भः शिशिरः हिरण्यगर्भः शिशिरः तपनो भास्करो रविः तपनो भास्करो रविः अग्निगर्भो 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 अदिते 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 पुत्रः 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 शङ्खः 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 शिशिरनाशनः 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 अग्निगर्भोदिते पुत्रः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः शङ्खः शिशिरनाशनः हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथः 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 तमोभेदी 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 ऋग्यजुः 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 सामपारगः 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 व्योमनाथस्तमोभेदी व्योमनाथः तमोभेदी ऋग्यजुः सामपारगः ऋग्यजुः सामपारगः घनवृष्टिरपाम् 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 मित्रो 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 विन्ध्यवीथि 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 प्लवङ्गमः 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 घनवृष्टिरपाम् मित्रो घनवृष्टिरपाम् मित्रो विन्ध्यवीथि प्लवङ्गमः विन्ध्यवीथि प्लवङ्गमः व्योमनाथस्तमोभेदी ऋग्यजुः सामपारगः घनवृष्टिरपाम् मित्रो विन्ध्यवीथि प्लवङ्गमः व्योमनाथस्तमोभेदी ऋग्यजुः सामपारगः घनवृष्टिरपाम् मित्रो विन्ध्यवीथि प्लवङ्गमः आतपि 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 मण्डली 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 मृत्युः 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 पिङ्गळः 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 सर्वतापनः सर्वतापनः
सर्वतापनः सर्वतापनः आतपी मण्डली मृत्युः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः पिङ्गळः सर्वतापनः कविर्विश्वो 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 महातेज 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 रक्तः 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 सर्व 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 भवोद्भवः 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 कविर्विश्वो महातेज कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः रक्तः सर्वभवोद्भवः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः आतपी मण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रह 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 ताराणां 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 ताराणाम् अधिपो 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 विश्वभावनः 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 नक्षत्रग्रहताराणां नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः अधिपो विश्वभावनः तेजसामपि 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 तेजस्वी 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 द्वादशात्मन् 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 नमोऽस्तु ते नमोऽस्तु ते नमोऽस्तु ते नमोऽस्तु ते तेजसामपि तेजस्वी तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते द्वादशात्मन्नमोऽस्तु ते नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय नमः पूर्वाय नमः पूर्वाय नमः पूर्वाय गिरये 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 पश्चिमायाद्रये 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 नमः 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 पूर्वाय गिरये नमः पूर्वाय गिरये पश्चिमायाद्रये नमः पश्चिमायाद्रये नमः नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः
नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय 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 जयभद्राय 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 हर्यस्वाय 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 नमो नमः नमो नमः नमो नमः नमो नमः जयाय जयभद्राय जयाय जयभद्राय हर्यस्वाय नमो नमः हर्यस्वाय नमो नमः नमो नमः नमो नमः नमो नमः नमो नमः सहस्रांशो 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 आदित्याय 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 नमो नमः नमो नमः नमो नमः नमो नमः नमो नमः सहस्रांशो नमो नमः सहस्रांशो आदित्याय नमो नमः आदित्याय नमो नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय नम उग्राय नम उग्राय नम उग्राय वीराय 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 सारंगाय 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 नमो नमः नमो नमः नमो नमः नमो नमः नम उग्राय वीराय नम उग्राय वीराय सारंगाय नमो नमः सारंगाय नमो नमः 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 पद्मप्रबोधाय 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 मार्ताण्डाय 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 नमो नमः नमो नमः नमो नमः नमो नमः नमः पद्मप्रबोधाय नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः मार्ताण्डाय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय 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 सूर्यायादित्य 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 वर्चसे वर्चसे
वर्चसे वर्चसे ब्रह्मेशानाच्युतेशाय ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे सूर्यायादित्यवर्चसे भास्वते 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 सर्वभक्षाय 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 रौद्राय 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 वपुषे नमः वपुषे नमः वपुषे नमः वपुषे नमः भास्वते सर्वभक्षाय भास्वते सर्वभक्षाय रौद्राय वपुषे नमः रौद्राय वपुषे नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय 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 हिमघ्नाय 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 शत्रुघ्नाय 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 अमितात्मने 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 तमोघ्नाय हिमघ्नाय तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने शत्रुघ्नायामितात्मने कृतघ्नघ्नाय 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 देवाय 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 ज्योतिषां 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 पतये नमः पतये नमः पतये नमः पतये नमः कृतघ्नघ्नाय देवाय कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः ज्योतिषां पतये नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्त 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 चामीकराभाय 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 वह्नये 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 विश्वकर्मणे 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 तप्तचामीकराभाय तप्तचामीकराभाय वह्नये विश्वकर्मणे वह्नये विश्वकर्मणे नमस्तमोभि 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 निघ्नाय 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 रवये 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 लोकसाक्षिणे लोकसाक्षिणे
लोकसाक्षिणे लोकसाक्षिणे तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष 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 वैभूतम् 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 तदेव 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 सृजति प्रभुः सृजति प्रभुः सृजति प्रभुः सृजति प्रभुः नाशयत्येष वैभूतम् नाशयत्येष वैभूतम् तदेव सृजति प्रभुः तदेव सृजति प्रभुः पायत्येष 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 तपत्येष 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 वर्षत्येष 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 गभस्तिभिः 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 पायत्येष तपत्येष पायत्येष तपत्येष वर्षत्येष गभस्तिभिः वर्षत्येष गभस्तिभिः नाशयत्येष वैभूतम् तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः नाशयत्येष वैभूतम् तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष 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 सुप्तेषु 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 जागर्ति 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 भूतेषु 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 परिनिष्ठितः परिनिश्चितः परिनिष्ठितः परिनिश्चितः एष सुप्तेषु जागर्ति एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः भूतेषु परिनिष्ठितः एष एष एवाग्निहोत्रं च एवाग्निहोत्रं च एष एष एवाग्निहोत्रं च एवाग्निहोत्रं च फलं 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 चैवाग्नि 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 होत्रिणाम् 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 एष एवाग्निहोत्रं च एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् फलं चैवाग्निहोत्रिणाम् एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्च वेदाश्च
वेदाश्च वेदाश्च क्रतवश्चैव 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 क्रतूनां क्रतूनां फलमेव च फलमेव च फलमेव च फलमेव च वेदाश्च क्रतवश्चैव वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च क्रतूनां फलमेव च यानि कृत्यानि यानि कृत्यानि यानि कृत्यानि यानि कृत्यानि लोकेषु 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 सर्व एष सर्व एष सर्व एष सर्व एष रविः प्रभुः रविः प्रभुः रविः प्रभुः रविः प्रभुः यानि कृत्यानि लोकेषु यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः सर्व एष रविः प्रभुः वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु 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 कृच्छ्रेषु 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 कान्तारेषु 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 भयेषु च भयेषु च भयेषु च भयेषु च एनमापत्सु कृच्छ्रेषु एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कान्तारेषु भयेषु च कीर्तयन् कीर्तयन् पुरुषः पुरुषः कीर्तयन् कीर्तयन् पुरुषः पुरुषः कश्चिन्न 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 वसीदति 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 राघव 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 कीर्तयन् पुरुषः कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव कश्चिन्नावसीदति राघव एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनं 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 पूजयस्वैनम् एकाग्रः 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 देवदेवं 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 जगत्पतिं जगत्पतिं पूजयस्वैनमेकाग्रो पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं देवदेवं जगत्पतिम्
जगत्पतिम् एतत् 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 त्रिगुणितं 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 जप्त्वा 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 युद्धेषु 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 विजयिष्यसि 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 एतत् त्रिगुणितं जप्त्वा एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि युद्धेषु विजयिष्यसि पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे अस्मिन् क्षणे अस्मिन् क्षणे अस्मिन् क्षणे महाबाहो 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 रावणं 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 त्वं वधिष्यसि त्वं वधिष्यसि त्वं वधिष्यसि त्वं वधिष्यसि अस्मिन् क्षणे महाबाहो अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि रावणं त्वं वदिष्यसि रावणं त्वं वधिष्यसि रावणं त्वं वधिष्यसि एवमुक्त्वा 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 तदागस्त्यो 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 जगाम च जगाम च जगाम च जगाम च यथागतं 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 यथागतम् एवमुक्त्वा तदागस्त्यो एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् जगाम च यथागतम् अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तथागस्त्यो जगाम च यथागतम् अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतत् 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 श्रुत्वा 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 महातेजो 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 नष्टशोको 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 अभवत्तदा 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 एतत् श्रुत्वा महातेज एतत् श्रुत्वा महातेज नष्टशोको भवत्तदा नष्टशोको भवत्तदा धारयामास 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 सुप्रीतो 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 राघवः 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 राघवः
प्रयतात्मवान् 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 धारयामास सुप्रीतो धारयामास सुप्रीतो राघवः प्रयतात्मवान् राघवः प्रयतात्मवान् एतत् श्रुत्वा महातेजाः नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् एतत् श्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यम् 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 प्रेक्ष्य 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 जप्त्वा तु जप्त्वा तु जप्त्वा तु जप्त्वा तु परम् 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 हर्षमवाप्तवान् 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 त्रिराचम्य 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 शुचिर्भूत्वा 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 धनुरादाय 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 वीर्यवान् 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 आदित्यं प्रेक्ष्य जप्त्वा तु आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् धनुरादाय वीर्यवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा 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 युद्धाय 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 समुपागमत् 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 रावणं प्रेक्ष्य हृष्टात्मा रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् युद्धाय समुपागमत् सर्वयत्नेन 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 महता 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 वधेतस्य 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 धृतोऽभवत् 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 रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधेतस्य धृतोऽभवत् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्
सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अधरविरवदन् अथरविरवदन् अधरविरवदन् अथरविरवदन् निरीक्ष्य रामम् निरीक्ष्य रामम् निरीक्ष्य रामम् निरीक्ष्य रामम् मुदितमनः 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 परमम् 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 प्रहृष्यमाणः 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 अधरविरवदन् निरीक्ष्य रामम् अथरविरवदन् निरीक्ष्य रामम् मुदितमनः परमम् प्रहृष्यमाणः मुदितमनः परमम् प्रहृष्यमाणः निशिचरपति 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 संशयं विदित्वा संशयं विदित्वा संशयं विदित्वा संशयं विदित्वा सुरगण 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 मध्यगतो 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 वचस्त्वरेति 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 निशिचरपति संशयं विदित्वा निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति सुरगणमध्यगतो वचस्त्वरेति अधरविरवदन् निरीक्ष्य रामम् मुदितमनः परमम् प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति अथरविरवदन् निरीक्ष्य रामम् मुदितमनः परमम् प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इत्यार्षे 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 श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये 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 आदिकाव्ये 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 युद्धकाण्डे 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 पञ्चाधिक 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 शततमः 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 सर्गः सर्गः इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये वाल्मीकीये आदिकाव्ये आदिकाव्ये युद्धकाण्डे युद्धकाण्डे पञ्चाधिकशततमः सर्गः पञ्चाधिकशततमः सर्गः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चाधिकशततमः सर्गः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चाधिकशततमः सर्गः
ఇప్పటి వరకు మనం ఆదిత్య హృదయం నేర్చుకున్నాం. ఇందులో కొన్ని సందేహాలు రావచ్చు. ఏంటంటే కొన్ని పుస్తకాల్లో ఒక్కొక్క చోట కొన్ని పదాలు వేరుగా ఉంటాయి. ఇప్పుడు మనం నేర్చుకున్న ఆదిత్య హృదయం కూడా సరి అయినదే. కాబట్టి సంకోచం లేకుండా నేర్చుకోవచ్చు, గమనించగలరు. యదక్షరపదభ్రష్టం మాత్రాహీనం తు యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవనారాయణ నమోऽस्तुते. కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి. స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిమహీసాః. గోబ్రాహ్మణేభ్యः శుభమస్తు నిత్యం. లోకాः సమస్తాः సుఖినో భవంతు. సర్వే జనాः సుఖినో భవంతు. సమస్త సన్మంగళాని సంతు. ఓం శాంతి శాంతి శాంతిః. వాసుదేవ.